शास्त्र सिद्धांत लेश संग्रहस्य प्रथम परिच्छेदे क्रियमाणमिदं अष्टमं भाषणं शुद्ध ब्रह्म जीवेश्वर मतभेदेन जगदुपादान विचारः अत्र विषयः। ओम श्रुति स्मृति पुराणानामालयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रित्वा प्रणमामि मुहुर्मुहुः। शुद्ध ब्रह्म जीवेश्वर मतभेदेन जगदुपादान विचारे संक्षेप शारीरकानुसारिणां मतम् आदौ विचार्यते। शुद्धं ब्रह्मैव जगदुपादानम् इत्यस्ति संक्षेप शारीरकानुसारिणाम् अभिप्रायः। अत्र ग्रन्थः पठ्यते। अथ शुद्धं ब्रह्म उपादानमिष्यते ईश्वर रूपं जीवरूपं वा। अत्र संक्षेप शारीरकानुसारिणः केचिदाहुः शुद्धमेव उपादानं जन्मादि सूत्र तद्भाष्ययोः उपादानत्वस्य ज्ञेय ब्रह्म लक्षणत्वोक्तेः तथा च आत्मनः आकाश संभूतः इत्यादि कारणवाक्येषु शबलवाचिनाम् आत्मादि शब्दानां शुद्धे लक्षणैवेति। एवं ग्रन्थः आचार्येण कृतः। विवरणादि मतावलंबिभिः प्रसिद्धीकृतायाम् अद्वैत बोधन प्रक्रियायां श्रवण संस्कारमापन्नाः वयं स्मः। ईदृशानाम् अस्माकम् एतन्मतश्रवणे शुद्धं ब्रह्मैव जगदुपादानम् इति संक्षेप शारीरकानुसारिणां मतस्य श्रवणे कदाचित् आश्चर्यमेव जायेत। मायोपाधि सहितं खलु ब्रह्म जगदुपादानं कथं नाम अत्र शुद्धम् आत्मतत्त्वं जगदुपादानम् उच्यते इति। सिद्धांत लेश संग्रहेपि न अधिकं प्राधान्यम् अस्य मतस्य कल्पितम्। वस्तुतस्तु अस्य मतस्य बहवः निहितार्थाः सन्ति। वेदान्तिभिरस्माभिः ते सुष्ठु विचार्य अवगन्तव्याः वर्तन्ते इत्येतावन्मात्रम् अत्र वच्मि। संक्षेप शारीरकस्य अनुसारिणः आचार्याः उक्तस्य मतस्य प्रमाणरूपेण जन्मादि सूत्रं तद्भाष्यञ्च गृह्णन्ति। शारीरक मीमांसायां विचार विषयत्वेन प्रतिज्ञातस्य ब्रह्मणः लक्षणं जन्मादि सूत्रेण उच्यते। किमिति जन्माद्यस्य यतः इति। तस्मात् जगज्जन्मादि कारणं ब्रह्म शुद्धमेव शुद्धस्य मुख्यस्यैव ब्रह्मणः शास्त्रे विचार विषयीभूतत्वात् इति अवगम्यते इत्यस्ति अत्र संक्षेप शारीरकानुसारिणां पक्षः। यत्र शास्त्रे क्वचित् शबलं ब्रह्म सोपाधिकं ब्रह्म इत्यर्थः तत् जगदुपादानत्वेन श्रूयते तत्र शबल ब्रह्मवाचके शब्दे लक्षणा अंगीकर्तव्या येन तत्रापि जगदुपादानं शुद्धमेव ब्रह्म अवगम्येत इति च इमे आचार्याः आहुः। अतएव उक्तम् आत्मनः आकाश संभूतः इत्यत्र आकाशादीनां संभव कारणत्वेन आत्मशब्दः प्रयुक्तः। आत्मशब्देन निर्दिष्टं यत् तत्त्वम् आकाशादि संभव कारणं तत् शबलं ब्रह्म भवति सोपाधिकं ब्रह्म भवति। अनात्मनः भिन्नत्वेन आत्मशब्देन निर्दिष्टत्वात्। तस्मात् तत्र तु शबलं ब्रह्मैव आकाशादि कारणत्वेन कल्पितम् इति प्रश्ने उच्यते न तथा। एवं अस्ति चेदपि आत्मशब्दे लक्षणां स्वीकृत्य शुद्धं ब्रह्मैव जगदुपादानम् इति अंगीकर्तव्यं भवति इति। अथ
अस्मिन् विचारे द्वितीयं मतं विवरणानुसारिणाम्। एतेषां मते तु मायाशबलं ब्रह्म अथवा ईश्वरः एव जगदुपादानं भवति। मतेऽस्मिन् आचार्येण विरचितः ग्रन्थः विवरणानुसारिणस्तु यस्सर्वज्ञः सर्वविद् यस्य ज्ञानमयं तपः तस्मादेतत् ब्रह्म नाम रूपमन्नञ्च जायते इति श्रुतेः सर्वज्ञत्वादि विशिष्टं मायाशबलम् ईश्वररूपम् एव ब्रह्म उपादानम्। अतएव भाष्ये अन्तस्तद्धर्मोपदेशात् सर्वत्र प्रसिद्धोपदेशात् इत्याद्यधिकरणेषु सैव ऋक् तत्साम तदुक्थं तद्यजुः तद्ब्रह्म सर्वकर्म सर्वकाम सर्वगन्ध सर्वरसः इत्यादि श्रुत्युक्तं सर्वोपादानत्व प्रयुक्तं सर्वात्मकत्वं जीवव्यावृत्तं ईश्वरलिंगम् इत्युपवर्णितम्। जीवेश्वर अनुस्यूत चैतन्य मात्रस्य सर्वोपादानत्वे तु न तत् जीवव्यावृत्तम् ईश्वरलिंगम् स्यात् इति। विवरणानुसारिणां मतम् अथ व्याख्यायते। मुण्डकोपनिषदः मन्त्रम् अत्र स्वमतस्य प्रमाणमुद्धरन्ति विवरणपक्षीयाः। उद्धृतायां मुण्डकश्रुतौ जगत्कारणभूतं ब्रह्म सर्वज्ञः इति सर्ववित् इति च निर्दिश्यते। श्री भगवत्पूज्यपादाः अस्याः श्रुतेः भाष्ये मुण्डकोपनिषद् भाष्ये अनयोः शब्दयोः अर्थम् एवमाहुः। सामान्येन सर्वं जानाति इति सर्वज्ञः, विशेषेण सर्वं वेत्ति इति सर्ववित्। एवं रूपेण सामान्येन विशेषेण च सकलवेत्रत्वं ब्रह्मणः मायोपाधिवशेन भवति। उपाधिं विना शुद्धस्य ब्रह्मणः सामान्येन विशेषेण वा सर्वज्ञत्वं सर्ववेत्रत्वं न संभवति इति खलु विवरणप्रस्थानगताः आचार्याः मन्यन्ते। अतः सर्वज्ञत्वादि विशिष्टं मायाशबलम् ईश्वररूपमेव ब्रह्म उपादानम् इति ते स्वीकुर्वन्ति। यस्माद्धि अत्र मुण्डकश्रुतौ सर्वज्ञः सर्वविदिति जगत्कारणं निर्दिष्टम्। सर्वज्ञत्वं सर्ववित्वं च जगत्कारणस्य चैतन्यस्य यदि भवेत् तर्हि तत् मायोपाधिकमेव स्यात् इति च विवरणप्रस्थानगताः अङ्गीकुर्वन्ति। अतः किं ज्ञायते? विवरणमतानुसारं प्रकृतमुण्डकश्रुतौ सर्वज्ञत्वेन सर्ववित्वेन सर्वज्ञत्वेन सर्ववित्वेन अपि च जगत्कारणत्वेन श्रुतं ब्रह्म ईश्वर चैतन्यं मायोपाधि विशिष्टं चैतन्यं तच्च जगत्कारणं भवति इति प्रकृतं मतम्। अथ अंतरधिकरणस्य सर्वत्र प्रसिद्ध्यधिकरणस्य च भाष्ये सर्वोपादानत्व प्रयुक्तं सर्वात्मकत्वं जीवव्यावृत्तम् ईश्वरलिंगम् इत्युपवर्णितं वर्तते। तद्भाष्ये एव अस्ति ब्रह्मसूत्रस्य। अनयोः अधिकरणयोः विचारविषयभूतासु श्रुतिषु पंचांगानि सन्ति प्रत्यधिकरणम्। अनयोः अधिकरणयोः विषयरूपेण याः श्रुतयः वर्तन्ते तासु जगदुपादानत्वेन श्रूयमाणः आत्मा जीवः वा आहोस्वित् ईश्वरः इति संशयः उत्थापितः तत्र सूत्रभाष्ये। एवं संशये स्थिते स ईश्वर एव भवितुम् अर्हति यस्माद्धि जगदुपादानभूतस्य तस्य सर्वात्मकत्वं श्रुतिभ्यः अवगम्यते। अत्र विषयभूताभ्यः श्रुतिभ्यः अवगम्यते इति। किंच तच्च जगदुपादानत्व प्रयुक्तं सर्वात्मकत्वं जीवव्यावृत्तम् ईश्वरलिंगम् अस्ति इति च भाष्यकारैः उक्तमस्ति अनयोः अधिकरणयोः। अतः किम्?
अतः ज्ञायते यत् जगदुपादानभूतः सर्वात्मकः ईश्वरः जीवव्यावृत्तमेव चैतन्यं भवति। एवमेव भगवत्पूज्यपादानाम् अभिमतम् इति। यस्माद्धि जीवेश्वर अनुस्यूत चैतन्य मात्रस्य सर्वोपादानत्वे तु न तद् जीवव्यावृत्तम् ईश्वरलिंगं स्यात्। यदि शुद्धं चैतन्यमेव जगत्कारणमिति गृह्यते तर्हि तद् जीवस्याप्यस्ति ईश्वरस्याप्यस्ति। जीवेश्वरयोः उभयोरपि तद् अनुस्यूतं समानरूपेण। तर्हि कथं जीवव्यावृत्तम् ईश्वरलिंगम् अस्ति तत्सर्वात्मकत्वम् इत्युच्येत भगवत्पादैः। तस्मात् जीवव्यावृत्तम् ईश्वरलिंगमेव यदि सर्वात्मकत्वं तर्हि तत् शुद्धस्य ब्रह्मणः न भवितुमर्हति। अतः तत् न शुद्ध ब्रह्म चैतन्यम् अपितु ईश्वर चैतन्यमेव इति विवरणानुसारिणः व्याख्यान्ति। एवं द्वितीयं मतं गतं। प्रकृत विचारे तृतीयं मतं जीवेश्वरौ जगदुपादान भूतौ इति। केषामाचार्याणामिति न स्पष्टीकृतम्। ईश्वरो यथा जीवोपि जगत उपादानं भवति इत्यस्ति प्रकृतं मतम्। ईश्वरोपि जगदुपादानं जीवोपि जगदुपादानम्। अत्र चत्वारि अवान्तरमतानि वर्तन्ते। प्रथमं मायाविद्ययोः भेदवादिनां मतं। मायाविद्ययोः भेदवादिषु एकदेशिनां मतं द्वितीयं। मायाविद्ययोः अभेदवादिनां मतं चतुर्थं। मायाविद्ययोः अभेदवादिषु एकदेशिनां मतं। प्रथमं जीवेश्वरौ जगदुपादानभूतौ द्वौ अपि जगदुपादानभूतौ इत्यत्र आदौ मायाविद्ययोः भेदवादिनां मतं। मायाविद्ययोः भेदवादिनां मतं पंचदश्याम् उल्लिखितमस्ति। श्लोकं पठामि। चिदानन्दमय ब्रह्म प्रतिबिंब समन्विता तमो रजः सत्वगुणा प्रकृतिर्द्विविधा च सा सत्वशुद्धि अविशुद्धिभ्यां मायाविद्ये च ते मते इति। पंचदश्याः मतमिदम् इति शास्त्रसिद्धान्तलेशसंग्रहे दीक्षितैः नोक्तम्। तथापि प्रसंगतः सादृश्यवशाद् इदमत्र उल्लिखितम्। अथ मायाविद्ययोः भेदवादिनां मतम् आश्रित्य दीक्षितेन विरचितः ग्रन्थः पठ्यते। वियदादिप्रपञ्चः ईश्वराश्रित माया परिणामः इति तत्र ईश्वरः उपादानम्। अंतःकरणादिकं तु ईश्वराश्रित माया परिणाम महाभूतोपसृष्ट जीवाविद्याकृत भूत सूक्ष्म कार्यमिति तत्र उभयोरुपादानत्वम्। अतएव एवमेवास्य परिद्रष्टुरिमाः षोडश कलाः पुरुषायणाः पुरुषं प्राप्य अस्तं गच्छन्ति इति श्रुतौ कलाशब्दवाच्यानां प्राणमनः प्रभृतीनां विदुषः विदेह कैवल्य समये विद्या निवर्त्य अविद्या कार्यांशाभिप्रायेण विद्यया उच्छेदः दर्शितः। गताः कलाः पंचदश प्रतिष्ठाः इति श्रुत्यन्तरे तदनिवर्त्य माया परिणाम महाभूत रूपोपष्टम्भक कार्यांशाभिप्रायेण तेषां स्वस्व प्रकृतिषु लयो दर्शितः इति माया विद्या भेदवादिनः। अयमर्थः। एतेषाम् आचार्याणां मते ईश्वरः कस्य उपादानम् इति चेद् उत्तरं भवति आकाशादि प्रपञ्चस्य इति। कस्मात् तस्य माया परिणाम कार्यत्वात् आकाशादि प्रपञ्चस्य व्यावहारिकस्य माया परिणाम कार्यत्वम्। माया तु
प्रकृतवादिनाम् आचार्याणां मते ईश्वरोपाधिरस्ति। अतः एतेषां मते ईश्वर एव उपादानकारणम् आकाशादि प्रपञ्चस्य। माया च ईश्वरोपाधिभूता माया आकाशादि प्रपञ्चस्य परिणामि कारणं भवति। अथ जीवः कस्य उपादानम्? उत्तरं भवति अन्तःकरणादिकस्य इति। कस्मात्? अन्तःकरणं मायाकार्यं यथा भवति तथा अविद्याकार्यम् अपि भवति। अविद्या च जीवोपाधिः। तस्मात् जीवोऽपि ईश्वरवत् अन्तःकरणस्य उपादानं भवति। अत्र इदं विशेषतः स्मरणीयम्। प्रकृतवादिनः केवलं जीव एव अन्तःकरणादिकस्य उपादानम् इति न मन्यन्ते। ईश्वरेण सह जीवोऽपि तस्य उपादानम् इति ते कलयन्ति। कस्मात्? अन्तःकरणादिकं प्रकृतवादिनां मते महाभूतोपसृष्टभूतसूक्ष्मेभ्यः जायते। महाभूतानि कानि? महाभूतानि ईश्वरोपाधेः मायायाः परिणामकार्याणि भवन्ति। तेभ्यो भिन्नानि भूतसूक्ष्माणि इत्युक्ते महाभूतेभ्यः भिन्नानि भूतसूक्ष्माणि जीवोपाधेः अविद्यायाः परिणामकार्याणि सन्ति। इमानि भूतसूक्ष्माणि अविद्याकार्याणि ईश्वराश्रित मायापरिणाम महाभूतैः सह उपसृष्टाः तिष्ठन्ति। परस्परं संसृष्टाः सम्बद्धाः इमे तिष्ठन्ति। एतेभ्यः मायापरिणाम महाभूतैः संसर्गं प्राप्तेभ्यः अविद्यापरिणामेभ्यः भूतसूक्ष्मेभ्यः इदमेव उक्तं महाभूतोपसृष्ट भूतसूक्ष्मेभ्यः इति। ईदृशेभ्यः भूतसूक्ष्मेभ्यः अन्तःकरणादिकं जायते। तस्मात् अन्तःकरणादिकं प्रति मायापि कारणमस्ति, अविद्यापि कारणमस्ति। मायोपाधिः यस्य अस्ति ईश्वरस्य सोऽपि कारणं भवति। तस्मात् अविद्या उपाधिः यस्य सोऽपि कारणं भवति जीवः। तस्मादेव ईश्वरेण सह जीवोऽपि अन्तःकरणादिकं प्रति कारणम् उपादानकारणम् इति एतन्मतीयैः आचार्यैः आकलितम्। अत्र प्रमाणरूपेण इमे वादिनः मायाविद्ययोः भेदवादिनः आचार्याः प्रश्नमुण्डकश्रुती उद्धरन्ति। प्रश्नश्रुतिं मुण्डकश्रुतिञ्च उद्धरन्ति। उद्धृतम्। तथा हि द्वयोरपि अनयोः श्रुत्योः म्रियमाणस्य तत्त्वविदः पुरुषस्य जीवन्मुक्तस्य सूक्ष्म शरीरस्य किं भवति इति उपदिश्यते। यः म्रियमाणः तत्त्ववित् तस्य सूक्ष्म शरीरं नश्यति वा उत लयं प्राप्नोति वा इत्येतत् अनयोः श्रुत्योः उच्यते। प्रश्नश्रुतौ किं श्रूयते? तस्य अन्तःकरणगतानां तस्य पुरुषस्य अन्तःकरणगतानां कलानां विनाशः दर्शितः। मुण्डकश्रुतौ तु तेषां कलानां स्वस्वकारणे लयो दर्शितः। अत्र आपाततः प्रतीयमानः कश्चन विरोधः कथं परिहर्तव्यः इति इमे वादिनः एवं वदन्ति। अन्तःकरणं मायाविद्ययोः द्वयोरपि कार्यैः जातं यथा उक्तम्। तस्मात् प्रश्नश्रुतौ अविद्याकार्याणां भूतसूक्ष्माणाम् आत्यन्तिकविनाशः बोधितः। कथं? विदुषः विद्यया अविद्या निवृत्ता। अविद्या निवृत्तिः जाता तस्य इत्यतः तस्य विदेहमुक्तिकाले अविद्याकार्याणां भूतसूक्ष्माणाम् आत्यन्तिकविनाशोक्तिः युज्यते। तर्हि मुण्डके यत् श्रुतं, मुण्डके तु लयः श्रुतः कलानां, तस्य का कथा? तत्र उच्यते मुण्डके तु अन्तःकरणस्य अवशिष्टानां मायाकार्याणां महाभूतांशानां विषये बोधितम् इति ग्राह्यम्। मायाविद्ययोः भेदाङ्गीकारात् अस्मिन् मते
विद्यया अविद्या निवृत्तौ अपि विदुषः माया तु न निवर्तते। तस्मात् माया कार्याणि महाभूतानि विदेहमुक्तस्य न नश्यन्ति। अतः तस्य अंतःकरणगतानां महाभूतांशानां तु विनाशः न भवति, अपितु स्वस्वप्रकृतिषु स्वस्वकारणेषु लयः भवति। स एव दर्शितः मुण्डकोपनिषदि इति। एवञ्च अनयोः श्रुत्योः समन्वयाय पूर्वोक्तं मतं जीवेश्वरौ द्वौ अपि अंतःकरणादिकं प्रति उपादानभूतौ इति यन्मतं तत् उपकरोति, उपकुर्वती इति लिखितम्, उपकरोति, उपकरोति इत्येव, भ्रमवशाद् उपकुर्वति इति। का भाषा इयम्? अनयोः श्रुतयोः समन्वयः कथं भवति? एतेषाम् आचार्याणां मते समन्वयः अस्य मतस्य स्वीकारे भवति। कस्य मतस्य? जीवेश्वरौ द्वौ अपि अंतःकरणादिकं प्रति उपादानभूतौ। जीवोपाधिरपि तत्र कारणम्, ईश्वरोपाधिरपि अंतःकरणादिकं प्रति कारणम् इति स्वीक्रियते चेत्, एवञ्च जीवेश्वरौ द्वौ अपि अंतःकरणादिकं प्रति उपादानं भवतः इति स्वीक्रियते चेत् अनयोः प्रश्नमुण्डकश्रुत्योः समन्वयः शक्यते। तस्मात् अनयोः श्रुत्योः समन्वयाय पूर्वोक्तमिदं मतम् उपकरोति इत्यतः अथवा उपकुर्वते, उपकुरुते इत्यतः तन्मतम् आभ्यामेव श्रुतिभ्यां प्रमाणीकृतं भवति। अथ जीवेश्वरौ जगदुपादानभूतौ इत्यत्र मायाविद्ययोः भेदवादिषु एकदेशिनां मतम्। एतेषां मते आकाशादि प्रपंचं प्रति ईश्वर एव उपादानं यथोक्तम्, अंतःकरणादिकं प्रति तु केवलं जीवः उपादानम्। अत्र केवलम् इत्येतत् विशेषतः स्मरणीयम्। ग्रन्थः यथा वियदादि प्रपंचः आकाशादि प्रपंचः इत्यर्थः ईश्वराश्रित माया परिणाम इति तत्र ईश्वरः उपादानं, तथा अंतःकरणादि जीवाश्रित अविद्या मात्र परिणामः इति तत्र जीव एव उपादानम्। एवञ्च पूर्वोक्तान्मतात् किञ्चित् भेदेन एकदेशिभिः एतैराचार्यैः स्वमतं प्रस्तुतम्। अत्र कः भेदः? पूर्वमते वियदादि प्रपंचं प्रति ईश्वरः, अंतःकरणादिकं प्रति ईश्वरोऽपि जीवोऽपि। अत्र एकदेशि मते तु यथा पूर्वं वियदादि प्रपंचं प्रति ईश्वर एव, अंतःकरणादिकं प्रति तु ईश्वरः नास्त्येव उपादानत्वेन, केवलं जीव एव उपादानम्। अयमस्ति भेदः। तर्हि कथं पूर्वोक्तश्रुत्योः अर्थसमन्वयो भवति इति शङ्का भवति। पूर्वोक्तयोः प्रश्नमुण्डकश्रुत्योः कश्चन आपाततः दृष्टः विरोधः भवद्भिः कथं व्यवस्थाप्यते इति शङ्का समुदेति। अत्र इमे एकदेशिनः समाधानम् एवं वदन्ति। प्रश्नश्रुतौ तस्य अंतःकरणगतानां, तस्य इत्युक्ते म्रियमाणस्य विदुषः, म्रियमाणस्य तत्त्वविदः पुरुषस्य अंतःकरणगतानां सर्वासामपि कलानां विनाशो दर्शितः। यस्माद्धि अंतःकरणं सम्पूर्णमपि अविद्यायाः एव कार्यम् एतेषां मते। तत्त्वविदः अविद्या च विद्यया निवृत्ता वर्तते। अतः अंतःकरणगतानां सकलकलानां निवृत्तिः प्रश्नश्रुतौ उक्ता तत्त्वविदः दृष्ट्या। तर्हि मुण्डकोपनिषदि तासां कलानां लयः खलु उक्तः इति चेदुच्यते। मुण्डकश्रुतौ तु तासामेव कलानां, सर्वासामपि कलानां, न तु अंशतः, सर्वासामपि कलानां तासामेव स्वकारणे लयः उक्तः। सत्यं पार्श्वस्थ पुरुषाणां दृष्ट्या। अत्र पू इति दीर्घः ह्रस्वः भवेत्, अनवधानात् दीर्घः जातः।
पार्श्वस्थ पुरुषाणां दृष्ट्या मुण्डकश्रुतौ लयः दर्शितः। एवं दृष्टिभेदेन अनयोः श्रुत्योः व्यवस्था भविष्यति इति इमे आचार्याः वदन्ति। पूर्वमते तु दृष्टिभेदेन न अंशभेदेन व्यवस्था कल्पिता। अंतःकरणगतानां कासाञ्चित् कलानां विनाशः, कासाञ्चित् अपराणां कलानां लयः इति अंशभेदेन व्यवस्था। अत्र तु सर्वासामपि कलानां विनाशोऽपि वक्तुं शक्यः, लयोऽपि वक्तुं शक्यः दृष्टिभेदेन। तत्त्वविदः दृष्ट्या विनाशः निवृत्तिः, पार्श्वस्थ पुरुषाणां दृष्ट्या तु स्वकारणे लयः इति। कलालयाधिकरणस्य भाष्याद् इदम् अवगम्यते इति च इमे वदन्ति। शाङ्करं भाष्यम् अत्र प्रमाणत्वेन आकलयन्ति। अथ जीवेश्वरौ जगदुपादानभूतौ इत्यत्र माया अविद्ययोः अभेदवादिनां मतम्। एतेषां मते, आचार्याणां मते, आकाशादि प्रपंचं प्रति ईश्वर एव उपादानं यथापूर्वम्, अंतःकरणादिकं प्रति तु जीव एव तादात्म्यवशाद् उपादानम्। अत्र तादात्म्यवशादिति विशेषतः स्मरणीयम्। ग्रन्थः पठ्यते। तद् अभेदवादिष्वपि केचित् यद्यपि वियदादि प्रपंचस्य ईश्वरः उपादानं तथापि अंतःकरणादीनां जीव तादात्म्य प्रतीतेः जीव एव उपादानम्। अतएव अध्यास भाष्ये अंतःकरणादीनां जीवे एव अध्यासो दर्शितः, विवरणे च प्रतिकर्म व्यवस्थायां ब्रह्मचैतन्यस्य उपादानतया घटादि संगित्वं जीवचैतन्यस्य तद् असंगित्वे अपि अंतःकरणादि संगित्वं च वर्णितम् इत्याहुः। प्रकृतवादिनां मते माया च अविद्या च अभिन्ना अस्ति। अतः माया अथवा अविद्या परमात्मनः उपाधिः भवति। अनया मायया अथवा अविद्यया उपहितः परमात्मैव ईश्वरः। जीवस्तु अंतःकरणे प्रतिबिंबितम् ईश्वर चैतन्यमस्ति। स्वस्मिन् जीवचैतन्यम् अस्तीत्यतः, इत्युक्ते स्वस्मिन् इत्युक्ते अंतःकरणे जीवचैतन्यम् अस्तीत्यत एव अंतःकरणमस्ति। नो चेत् अंतःकरणं नश्यति। अंतःकरणं कथमस्ति, कस्मात् अंतःकरणं वर्तते? तस्मिन् अंतःकरणे जीवचैतन्यं प्रतिबिंबितम्। प्रतिबिंबरूपेण ईश्वर चैतन्यं वर्तते, यद् जीवचैतन्यमित्युच्यते। एवं जीवचैतन्य सहितमेव अंतःकरणम्। अतएव जीवतादात्म्यम् अंतःकरणस्य कारणं वक्तव्यमापतितम्। अंतःकरणं कस्मादस्ति? जीवचैतन्यं तस्मिन् अस्तीत्यतः, स्वस्मिन् अस्तीत्यतः। तस्मात् अंतःकरणस्य कारणं किम्? इदं जीवतादात्म्यं। जीवचैतन्येन स्वस्य तादात्म्यमेव अंतःकरणस्य कारणम् इति वक्तव्यम्। इदमत्र विशेषतः बोध्यम्। प्रतिकर्म व्यवस्था इति शब्दः आगतः। अनेन शब्देन विवरणे प्रकाशात्मयति श्रीचरणैः तद्विषये यत्र विचारः कृतः, प्रतिकर्म विषये यत्र विचारः कृतः तत् स्थानं ग्राह्यम्। अत्र एतैः वादिभिः स्वमतपोषणाय अध्यासभाष्यम् उद्धृतम्, किञ्च प्रकाशात्मयतिपादानां पंचपादिका विवरणम् उल्लिखितम्। अध्यासभाष्योक्तं तु स्पष्टम्। भवद्भिः अध्यासभाष्यं पूर्वमधीतमेव। वेदान्ते युक्ततमेभ्यः आचार्येभ्यः भवद्भिः अध्यासभाष्यमधीतम्। यदि तद्विषये संशयः स्यात् भवतां न दोषः, आचार्यस्यैव दोषः, अङ्गीकरोमि। विवरणे प्रतिकर्म व्यवस्था विषये यदुक्तं तत् किञ्चित् व्याख्यायते। विवरणे प्रतिकर्म व्यवस्थाख्याद् विचाराद् यदुल्लिखितं तस्य अयं सारः। जीवः कदापि अयम् अहं घटः इत्यादि तादात्म्यं नानुभवति। घटं दृष्ट्वा अहं घटः इति नानुभवति खलु।
अहम अंतःकरणमित्येवं तादात्म्यं तु अनुभवति। मनसा अंतःकरणेन सह जीवचैतन्यं तादात्म्यम् अनुभवति इति सर्वेषां स्पष्टम्। तस्मात् जीवस्य अंतःकरणादि संगित्वमस्ति। अतएव घटादि बाह्य प्रपंचस्य जीवः उपादानं नास्ति चेदपि कस्मात् घटादि पदार्थेन सह तादात्म्यं न अनुभवति। यदि उपादानं स्यात् तर्हि घटादि बाह्य प्रपंचेन सह अपि तादात्म्यं सह अनुभवेत्, नानुभवति। अंतःकरणेन सह तादात्म्यं जीवः अनुभवति। तस्मात् अंतःकरणस्य स उपादानम् इति वक्तव्यम्। यद्यपि जीवस्य उपाधिभूता नास्ति माया वा विद्या वा अस्मिन् मते, तथापि जीवः अत्र उपादानमिति, अंतःकरणं प्रति उपादानमिति अंतःकरणेन सह तस्य तादात्म्यानुभवात् स्वीकर्तव्यम् आपतितम् इत्यस्ति अस्य मतस्य सारः। जीवेश्वरौ जगदुपादानभूतौ इत्यत्र माया विद्ययोः अभेदवादिषु एकदेशिनां मतं पश्यामः। एतेषां मते अंतःकरणादि सहितस्य संपूर्णस्यापि आकाशादि व्यावहारिक प्रपंचस्य ईश्वर एव उपादानम्। ईश्वर एव उपादानम् अंतःकरणस्यापि। प्रातिभासिकस्य स्वाप्न प्रपंचस्य तु जीवः उपादानम् इति जीवस्य उपादानत्वं केवलं स्वाप्न प्रपंचं प्रति इमे स्वीकुर्वन्ति। अंतःकरण सहितस्य व्यावहारिकस्य प्रपंचस्य संपूर्णस्यापि ईश्वरे एव उपादानं, तत्र जीवस्य भूमिका कापि नास्ति इत्येव उच्यते। ग्रन्थः पठ्यते। कृत्स्न व्यावहारिक प्रपंचस्य ब्रह्मैव उपादानं, जीवस्तु प्रातिभासिकस्य स्वाप्न प्रपंचस्य। कृत्स्न प्रसक्तिर निरवयवत्व शब्दकोपो वा इत्यधिकरणे ब्रह्मणो जगदुपादानत्वे तस्य कार्त्स्न्येन जगदाकारेण परिणामे विकारातिरेकेण ब्रह्माभावो वा एकदेशेन परिणामे निरवयवत्व श्रुति विरोधो वा प्रसज्यते इति पूर्वपक्षे आत्मनि चैवं विचित्राश्च हि इति सूत्रेण विवर्तवादाभिप्रायेण स्वप्नदृशि जीवात्मनि स्वरूप अनुपमर्देन अनेकाकार स्वाप्न प्रपंच सृष्टिवत् ब्रह्मणि वियदादि सृष्टिरुपपद्यते इति सिद्धान्तितत्वात्। अत्र अधिकम् आलोच्यं नास्ति, स्पष्टमेव। भाष्येऽस्मिन् किमस्ति? भाष्येऽस्मिन् ब्रह्मशब्दवाच्येन ईश्वरेण व्यावहारिक प्रपंच सृष्टिः भवति इत्युक्तम्। ईश्वरेण व्यावहारिक प्रपंच सृष्टिः उक्ता, जीवेन च प्रातिभासिक प्रपंच सृष्टिश्च उक्ता। तर्हि जीवः अस्ति प्रातिभासिक प्रपंच सृष्टेः उपादान कारणं, व्यावहारिक प्रपंच सृष्टेस्तु ईश्वरः। पुनः वदामि, भाष्येऽस्मिन् ब्रह्मशब्दवाच्यः ईश्वरः व्यावहारिक प्रपंच सृष्टिं करोति इत्युक्तम्, प्रातिभासिक प्रपंच सृष्टिं जीवः करोति इत्युक्तम्। तस्मात् किम् अवगम्यते? भाष्यकारेण अत्र व्यावहारिक प्रपंचं संपूर्णं प्रति सान्तःकरणस्य व्यावहारिक प्रपंचस्य ईश्वरे एव उपादानमिति स्वीकृतं भाष्यकारैः इति अवगम्यते। प्रातिभासिक प्रपंच सृष्टेः जीव एव उपादान कारणम् इति च अङ्गीकृतमिति ज्ञायते इति भाष्य प्रामाण्यम् आश्रित्य इदं मतम् एतैः पोष्यते। अथ शुद्ध ब्रह्म जीवेश्वर मतभेदेन जगदुपादान विचारेऽस्मिन् चतुर्थं मतं जीव एव जगदुपादानम् इति। मतमिदं दृष्टिसृष्टिवादिनाम् आचार्याणां भवति। शंकर भगवत्पादेभ्यः परम् आगतेषु दृष्टिसृष्टिवादिषु अतीव प्रसिद्धाः सन्ति श्री प्रकाशानंद सरस्वती स्वामिनः। दृष्टिसृष्टिवादे
जीवेन स्वप्नवत् कल्पितोऽस्ति निखिल प्रपञ्चः व्यावहारिकोऽपि इत्युच्यते। एतेषां मते केवलं जीव एव सर्वप्रकारस्यापि प्रपञ्चस्य उपादानं भवति, यथा स्वप्नद्रष्टा तथा। ग्रन्थः जीव एव स्वप्नद्रष्टृवत् स्वस्मिन् ईश्वरत्वादि सर्वकल्पकत्वेन सर्वकारणम् इत्यपि केचित्। अत्र यथा स्वप्ने कश्चन स्वप्नस्थम् ईश्वरमपि कल्पयति, तद्वत् व्यावहारिकप्रपञ्चस्य ईश्वरमपि जीव एव कल्पयति। तर्हि जीवसहितस्य प्रपञ्चस्य, क्षम्यताम्, ईश्वरसहितस्य प्रपञ्चस्य जीवः कल्पयिता स्रष्टा। सम्यक् मतमिदम्। दृष्टिसृष्टिवादस्य विषये अग्रेपि विचाराः वर्तन्ते। सूक्ष्मः अस्ति अयं पक्षः दृष्टिसृष्टिवादः। तत्र विषयमिमम् अग्रे यथा प्रसङ्गम् इतोपि आलोचयिष्यामः। एवञ्च अयं विचारः अत्र समाप्तः।